भगवतो वीर्येण बहवदस्तेजसां बहवदकर्मणां बहवदानगृहीतो बहवदानज्ञातो भावत्कर्म करिष्यामि तद्भगवान् अनुमन्यताम् शाम्यन्त पापानि शाम्यन्वादितयः शुभानि वर्धन्तां वर्धतां शुभानि शाम्यन्त घोराणि शाम्यन्त पापानि शाम्यन्वादितयः शुभानि वर्धन्तां वर्धतां शुभानि शाम्यन्त घोराणि शाम्यन्त पापानि शाम्यन्वादितयः शुभानि वर्धन्तां वर्धतां शुभानि श्रौतस्मार्तादिकं कर्मणिकलं यनसोत्रितं तस्मै समस्तवेदार्थविदे विघ्नसे नमः श्रुतस्मृतिरदीपूर्णं शास्त्रकल्लोलसङ्कुलं विष्णुपद्युतकं शुद्धं वन्दे श्रीविघ्नार्णवो श्रीलक्ष्मीवल्लभारम्भां विघ्नामुनिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः श्रीमद्विघ्नसमहागुरवे नमः बुद्ध्यास्महविर्नमसो वसत्या मित्रं देवं हृदयन्नोऽस्तु अनोराधानभिषान् वर्षयन्तः सदन्देवेम सुरसवीराः इदं ब्रह्मपुणीमये ब्रह्मा पुनादो भूर्भुवस्वरोम् शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्यद्दशवक्राद्या पारिषद्या परश्रुतं विघ्नं विघ्नं सततं विश्वक्षेणं नमाश्रये श्रीगोविन्द गोविन्द गोविन्द अध्यश्री भगवत महापुरुषस्य महाविष्णुपराज्ञायां प्रवर्धमानस्य आद्यब्रह्मणा दैवस्वर मन्वन्तर कलियोग प्रथमपाद जम्बोद्वीप भारतवर्ष पर्वतखंड शगाब्द मैराह दक्षिणधीर चोट्टलमंडल आग्नेयकोण आंध्र प्रदेश अस्मिन् वर्तमान प्रवारीक प्रभवाधि षट्संवत्सराणां श्री क्रोधिनामसंवत्सरे उत्तरायण हेमन्तऋतु मकरमास शुक्लपक्ष पौर्णम्यास्यायां आश्रयः प्रभासरयुक्तायाम् आश्लेषा नक्षत्रयुक्तायां शुभनक्षत्र शुभयोग शुभगणन हेमङ्गुण विशेषेण वशिष्ठायाम् अस्यां शुभदिनोः श्री असुरेवरकुमरा श्री कलाम्बाकम्बुरनिवासनः श्री अलभेरमङ्गारमेर श्री बद्धावरमेर श्री श्रीनिवासस्वामिनः दैवागमोत्रोद्भवस्य सिंहत्तेन करक्षे